विश्वानि देव सवितर्दुरितानि परासुव यद्भद्रं तन्म आसुव। नारायणं निखिल पूर्ण गुणार्णमुच्च सूर्यामित द्युतिमशेष निरस्तदोषं सर्वेश्वरं गुरुमजेश नुतं प्रणम्य वक्ष्यामि ऋगर्थम् अतितुष्टिकरं तदस्य। लसतु श्रीमदानंद तीर्थेन्दुर्नो हृदंबरे यद्वचश्चंद्रिका स्वांत संतापं विनिकृन्तति। तपस्वाध्याय शुश्रूषा कृष्णपूजारतं मुनिं विश्वेशमिष्टदं वन्दे परिव्राट् चक्रवर्तिनम्। गुरुभ्यो नमः। परमपूज्याः श्री विद्याप्रसन्नतीर्थ श्रीपादाः येते शास्त्रे आधुनिक विचारेषु च विद्वांसः ते एव अस्मरन् सत्यनारायणाचार्येण साकं पूर्णप्रज्ञ विद्यापीठे अध्ययनमभूत्। सतीर्थोऽस्ति मम इति स्मरन्ति पूज्याः। तेषां चरणसन्निधौ साष्टाङ्गं प्रणिपत्य तेषाम् आशिषा आदेशेन च साम्प्रतिकं विचारम् आरभे। मान्याः धनञ्जयाचार्याः वेदवेदान्त अध्ययन शोध संस्थायाः निदेशकाः विद्वांसः आनन्दतीर्थ सग्री महोदयाः ये वेदव्यास संशोधन केन्द्रस्य निदेशकाः अन्ये च विद्वांसः श्रोतारः जिज्ञासवः ये उपस्थिताः ते सर्वेपि अभिनन्द्यन्ते मया। ऋग्भाष्यम् सर्वमूलग्रन्थस्य चिन्तनं यद्यप्यत्र प्रवर्तितं। सर्वमूला इति शब्दः श्रीमन्मध्वाचार्यैः विरचितानां ग्रन्थानां विषये प्रवर्तते। यद्यपि सर्वमूल शब्दः रूढः यौगिकश्च भवितुमर्हति। यः यः वेदान्त विषयकः विचारः प्रवर्तते तस्य सर्वस्यापि मूलं प्रमाणम् इदं भवितुमर्हति माध्वं शास्त्रम् इति। तत्सर्वं माध्वशास्त्रं सर्वमूलशब्देन अभिधीयते। तत्र अन्यतमः ग्रन्थः ऋग्भाष्यम्। ऋचां भाष्यं ऋग्वेदस्य भाष्यं। प्रप्रथमं किञ्चिदिव उपोद्घातरूपेण ऋग्वेदस्य विषये वक्तुम् इच्छामि। ततः परं शास्त्रे वयं प्रविशामः। तत्र शास्त्रप्रवेशश्च एवं भवितुमर्हति। ये अत्र शृण्वन्ति श्रोतारः सन्ति तेषां प्रश्नाः नितरां भवेयुः। श्रवणकाले येषां प्रश्नाः न जायते ते निद्रान्ति अथवा न शृण्वन्ति। शृण्वन्ति चेत् प्रश्नाः भवन्ति श्रोतॄणां। तेषां प्रश्नानाम् उत्तरदानाय प्रश्नानां पृच्छायाम् अपि अवकाशः अत्र भवितुमर्हति। परन्तु मम उपन्यासकाले एव मध्ये मध्ये प्रश्नाः भवन्ति चेत् श्रोतॄणाम् अन्येषां क्लेशाय सह भवेत्। अपि च तस्य प्रश्नस्य उत्तरम् अनुपदमेव मदीये भाषणे भवितुमर्हति इत्यतः प्रश्नपृच्छायाः कालः व्यर्थः भवेत् इत्यभिप्रायेण मध्ये प्रश्नस्य अवकाशः अत्र न दीयते। मया एव कालः सूच्यते। यदि इदानीं जिज्ञासा अस्ति पृच्छन्तु इति तदा प्रष्टुं शक्नुवन्ति। अथवा अद्यतन उपन्यासस्य समाप्तिकाले भवन्तः भवदीयान् प्रश्नान् आनन्दतीर्थ सग्री महोदयस्य सन्निधौ प्रेषयन्ति चेत् सः मां प्रति प्रेषयति। तद्विषये श्वः
करिष्यमाण भाषणे उपन्यासे पुनः उत्तरदानाय अवकाशः भवितुमर्हति। वेदः यद्यपि वेदशब्दस्य अर्थः वेदयन्ति इति, वेदयन्ति इति वेदाः विदज्ञाने इति मूलधातोः करणे करणार्थे निष्पन्नोऽयं शब्दः। ये वेदयन्ति ये च ज्ञापयन्ति ते वेदशब्दाभिधेयाः भवन्ति। एवं तर्हि यद्यपि कुमारसम्भव रघुवंशादि काव्यानि अपि वेदाः भवितुमर्हन्ति, वेदयन्ति खलु तेऽपि विषयान्, अथापि असाधारण्येन निर्देशाः भवन्ति इत्येकः न्यायः। असाधारणं विषयं ये वेदयन्ति ते एव वेदपदाभिधेयाः भवन्ति इति। असाधारण विषयो नाम यः इन्द्रियैः ज्ञातुम् अशक्यः, नाम प्रत्यक्ष अगोचरः, यश्च अतर्क्यः, अनुमान अगम्यः, अनुमातुमपि अशक्यः, तादृशं विषयं यः स्वेन इन्द्रियेण अदृष्टं ऊहा विषयः अपि यः न भवति, तादृशं विषयं वक्तुमपि न शक्नोति, तादृशं विषयं नाम पौरुषेय वाचाम् अगोचरम्, अनुमान अविषयं, प्रत्यक्ष अगोचरं विषयं वेदयन्ति ये ते वेदाः भवन्ति। वेदः पिप्पलाद श्रुतिरपि वक्ति नेन्द्रियाणि नानुमानं वेदाह्येवैनं वेदयन्ति तस्मादाहुर्वेदाः इति। यतः एते अनुमान प्रत्यक्षाद्यगोचरं विषयं वेदयन्ति, धर्मम् अधर्मं स्वर्गं नरकं मोक्षं विशिष्य परमात्मानं देवतास्वरूपं वेदयन्ति इति कृत्वा एते वेदाः भवन्ति। ते च वेदाः चतुर्था विभिन्नाः ऋग्यजुस्सामाथर्वरूपेण। तत्र प्रत्येकं वेदेषु पुनः संहिता ब्राह्मण आरण्यक उपनिषद् रूपेण चतुर्था भेदः वर्तते। अयं विषयः सामान्यतः सर्वैः विज्ञातप्रायः। तत्र प्रथमः भागः संहिता। ऋग्वेदीया संहिता ऋक्संहिता इति व्यवह्रियते। एवमेव यजुस्संहिता सामसंहिता आथर्वणसंहिता चेति संहिताः चतुर्धा विभक्ताः। तत्र ऋग्वेदस्य विषये अनेके भाष्यम् अकार्षुः। वेदभाष्य विरचिता सायणाचार्यस्तु प्रसिद्ध एव, यतः न केवलं ऋचां व्याख्यां चकार, सर्वेषां वेदभागानामपि सायणः व्याख्यां चकार इति कृत्वा सायणभाष्यम् आसेतु हिमाचलं प्रथितं वर्तते। षड्गुरुशिष्यस्यापि भाष्यं प्रसिद्धम्। अन्यानि अपि भाष्याणि तत्र तत्र प्रथितानि, क्वचित् क्वचित् संप्रदाय प्रवर्तकेषु प्रथितानि वर्तन्ते। तत्र अन्यतमं भाष्यं भवितुमर्हति श्रीमन्मध्वाचार्येण विरचितं ऋग्भाष्यम्। एते मध्वाचार्याः दक्षिणभारते कर्नाटकस्य एकस्मिन् भागे उडुपी क्षेत्रस्य सन्निधौ पाजकक्षेत्रम् इति यः ग्रामः, तस्मिन् ग्रामे इतः सार्धसप्तशत वर्षेभ्यः प्राक् अवतरन्। स च कालः आश्वयुजमासस्य शुक्लपक्षे दशमी तिथिरासीत् इति कृत्वा एषा या विजयदशमी वर्तते आश्वयुज शुक्लदशमी, तस्यां तिथौ मध्वजयन्ती इति उत्सवः मध्वाचार्याणां शिष्यैः सर्वत्र अनुष्ठीयते। अयं पर्वकालः वर्तते, मध्वजयन्ती पर्वकालः। अतएव मध्वाचार्यस्य योगदानं यद्वर्तते तस्य प्रसिद्धिः सर्वत्र भवेत्, सर्वेषामपि ज्ञानवृद्धिः भवेत् इत्यभिप्रायेण संस्थाद्वयेन अयं कार्यक्रमः आयोजितः। तत्र प्रप्रथमं ऋग्भाष्यं स्वीकृतम्। यद्यपि ज्ञातुं तथा गृहीतुं तस्य विषयस्य आत्मसात्करणे महान् क्लेशः क्वचित् भवति। यावच्छक्यं तावत्
सुललिततया यथा छात्राणामपि ज्ञानं भवेत् तथा ज्ञापयितुं मया प्रयत्नः केवलं क्रियते। ऋचां भाष्यम् इदम् अवश्यं ऋग्वेदस्य भाष्यं कर्तव्यं भवति, यतः यः गहनार्थः सः व्याख्यातुं योग्यः भवति। ऋग्वेदस्य ज्ञानं तु क्लिष्टम् इत्यत्र नास्ति विप्रतिपत्तिः। कृत्वी इति शब्दः भवति वेदे। कृत्वी इति शब्दस्य कोऽर्थः? सामान्यः यः संस्कृतं सामान्यतः पाणिनीय व्याकरणाध्ययन पुरस्सरम् अधीतवान् अर्थकरणे महान् क्लेशः भवति। व्याकरणीय लौकिक व्याकरणात् अत्यन्तं क्वचित् वेद व्याख्याने स्खलश्यतु शब्दः आगच्छति। मघ शब्दः नास्ति। इत्थञ्च अर्थः एतस्य धनवान् इत्यस्य धनी इत्यर्थः। मघवान् इत्यस्य तदा वेदेषु मघ शब्दः मखार्थः इति अस्माभिः ज्ञातव्यः भवति। कथं मख शब्दः मघ इति शब्दे इति रूपेण प्रयुज्यते? तत्र एकं सूत्रमस्ति। नेदं पाणिनीयं सूत्रं प्राचीनं सूत्रं महाव्याकरणे दृश्यते इति स्वतः भाष्यकारः आह तृतीयोतिशये इति तत्सूत्रम्। यदा अतिशयद्योतनं कर्तव्यं भवति तदा वस्तुतः तत्र यः वर्णः प्रयोगः अकारस्य प्रयोगस्थाने इकारः अ आ इ ई उ इत्येवं खलु वर्णक्रमः अचां पाणिनीय माहेश्वर सूत्रमादाय नैतद्वक्तव्यं। परन्तु अज आनंद इंद्र ईशादि मातृकान्यासः यः वर्तते तदनुसारेण वैदिक पंथानम् अनुसृत्य अ आ इ ई उ उ इत्येवं क्रमेण वर्णाः गच्छन्ति। तत्र अकारस्य तृतीयः वर्णः इकारः भवति। अकारस्य स्थाने इकारः प्रयुज्यते चेत् सः अतिशयद्योतकः भवति। तद्यथा हर शब्दः हरिशब्दश्च दृश्यते। हरः इति शब्दस्य कोऽर्थः? हरति प्राणान् इति हरः अथवा हरत्यनिष्टम् इति हरः। हरति इति हरः अस्माकम् अनिष्टं स्वीय नामस्मरणमात्रेण हरति इति परशिवः हरशब्दाभिधेयः भवति। अथवा संहारकर्ता इत्यभिप्रायेण हरति प्राणान् इत्यर्थे हरः इत्युक्ते शिवः भवति, रुद्रः भवति। अतिशयहरणं यत्र वक्तव्यं भवति नाम सर्वसंहारकः हरति हरमपि मृत्युमृत्युः इत्यभिप्रायः यदा वक्तव्यः भवति तदा हरति इति हरिः इति रूपनिष्पत्तिः भवति। अतिशयेन हरति प्राणान् सर्वस्यापि प्राणान् हरति इत्यभिप्रायेण हरिशब्दः निष्पन्नः भवति। यः संहर्ता लोकस्य तादृश संहर्तारम् अपि हरति तस्य प्राणमपि हरति इत्यभिप्राये हरशब्दः एव हरि इति शब्दे रूपेण प्रयुज्यते। तत्र अकारस्य स्थाने इकारः यः प्रयुक्तः सः अतिशयद्योतकः इति शास्त्रसम्प्रदायः। वेदेष्वप्येवमेव मख शब्दः यज्ञं वक्ति, ज्ञानयज्ञमपि वक्ति, आहुतिप्रदानरूप कर्म अपि वक्ति। मख शब्दः मखेषु इज्यः मखवान् भवति। इज्यत्वेन मखाः अस्य सन्ति इति मखवान् इति शब्दनिष्पत्तिः भवति। मखवान् एव अतिशयेन मखवान् मघवान् इति उच्यते। तत्र सम्बुद्धौ मघवन् चित्रमर्चा इति शब्दः निष्पद्यते। विदा मघवन् विदा इत्यत्र मघवन् शब्दः श्रूयते। तत्र मघवन् इत्युक्ते यज्ञेषु इज्यः। हे मघवन् नाम हे यज्ञेज्य इत्यर्थः। यज्ञेज्य इति शब्दः प्रयुज्यते चेत् सर्वोऽपि ज्ञातुं शक्नोति। परन्तु मघवान् इति शब्दः प्रयुज्यते इत्युक्ते अर्थज्ञानाय क्लेशः भवति। गुरुमुखेन अध्ययनं कर्तव्यं भवति।
तादृश अत एव वेदेषु तृतीयोतिशये दीर्घोतिशये इत्याद्यनेकानि सूत्राणि अपाणिनीयानि पाणिनीसु ग्रन्थे पाणिनीयशास्त्रे अदृश्यमानानि अपि प्रयुज्यन्ते इत्यतः तेषां ज्ञानाय अवश्यम् एतस्य व्याख्या कर्तव्या इत्यतः श्रीमन्मध्वाचार्यैः सर्वलोकोपकाराय ऋचां भाष्यद्वारा वेदार्थकरणे मार्गदर्शनं कृतमस्ति। कुत उच्यते मार्गदर्शनमिति? श्रीमन्मध्वाचार्याः समग्रस्य ऋग्वेदस्य व्याख्यां न चकार। सः ऋग्वेदस्य आदिम 40 सूक्तानां केवलं व्याख्यां चकार। तावता एव व्याख्यानेन मार्गं प्रादर्शयत्। एवं वेदव्याख्या कर्तव्या। यः पुरुषः श्रद्धया श्रीमदाचार्यैः श्रीमन्मध्वाचार्यैः विरचित भाष्यं ऋग्भाष्यम् अधीते समग्रं शिरसि धारयति सः अवशिष्टानां वेदानां व्याख्याने समर्थः भवति। सः मार्गं परित्यज्य न गच्छति, वेदस्य अपार्थं न करोति। किंचन वाक्यं वर्तते, बिभेत्यल्पश्रुताद् वेदः मामयं प्रचलिष्यति। यः अल्पश्रुतः अल्पज्ञः पुरुषः वर्तते सः यदि वेदव्याख्याने प्रवृत्तः भवति तदा वेदाभिमानी देवताः एव बिभ्यति। तेषां भयं भवति, कंपनं जायते शरीरेषु। कुतः? मामयं प्रचलिष्यति। अयं मदीयम् अर्थं वक्तुं प्रवृत्तः पुरुषः यस्य कस्याप्यर्थं मधुपरि आरोपयित्वा स्वस्य शिरसि विद्यमानम् अर्थं मधुपरि आरोप्य अयं एतस्य अर्थः इति वदन् मामेव सः नाशयति इति वेदाभिमानिनः एव कुप्यन्ति, बिभ्यन्ति इति एकं वाक्यं प्राचीनं श्रूयते। अतः वेदार्थकरणे विशिष्य ज्ञानमपेक्षितं। सर्वज्ञाः एव वेदव्याख्यातारः भवन्ति। तेषां व्याख्याम् अधीत्य वयमपि एतैः यत् न व्याख्यातं तस्यापि वेदस्य अर्थं ज्ञातुं यदि प्रभवेम तर्हि अध्ययनं स्फुटं जातम् इति निश्चेतुं शक्नुमः। प्रकृते अहं भाष्यं ऋग्भाष्यं प्रविशामि। ऋग्भाष्ये यद्वैशिष्ट्यं वर्तते तद्यद्यपि मया वक्तव्यं। मध्ये मध्ये सूक्तस्य व्याख्यानावसरे एव तन्निरूप्यते। तत्र श्रीमन्मध्वाचार्याः ऋग्वेदस्य आदिममन्त्राणां व्याख्यानं कर्तुं प्रप्रथमं मङ्गलाचरणं चक्रुः। तत्र नारायणं ते प्रणमन्ति, सकलदोषदूरं सकलगुणार्णवं भगवन्तं नारायणं नमस्कृत्य ते वदन्ति अहं ऋगर्थं वक्ष्यामि। वक्ष्यामि ऋगर्थमति तुष्टिकरं तदस्य। ऋगार्थं वक्ष्यामि। ऋक् शब्दः ऋग्वेदे एव रूढः। उच्चैः ऋचा क्रियते इत्यत्र ऋक् शब्दस्य ऋग्वेद इत्यर्थः। ऋचा नाम ऋग्वेदेन इत्यर्थः प्रसिद्धः। तथा च रूढ्या ऋक् शब्दः वेदे ऋग्वेदे एव भवितुमर्हति। अत एव पश्यता येषु चतुर्षु वेदेषु ऋग्वेदस्य प्राधान्यं वर्तते इति श्रीमन्मध्वाचार्याणां सिद्धान्तः। अत एव वेदानां निरूपणावसरे ऋग्यजुः सामाथर्वाख्याः इति प्रथमतः ऋग्वेदः व्यवह्रियते। अग्नेः ऋग्वेदः, वायोः यजुर्वेदः, आदित्यात् सामवेदः इत्यादिषु अपि तथैव। ऋचः सामानि यज्ञिरे इत्यत्रापि ऋग्वेदस्यैव प्रथमतः निर्देशः। इदं ज्ञापयति वेदेषु ऋचां ऋग्वेदानां प्राधान्यं वर्तते इति। तत्र ज्ञापनं स्वयं भाष्यादौ श्रीमदाचार्यः करोति। ऋग्वेदस्य एका उपनिषत् दशोपनिषत्सु अन्तर्भवति, ऐतरेयोपनिषत्। एषा एका एव बह्वृचां नाम ऋग्वेदीयानाम् उपनिषत् वर्तते। तत्र ऋग्वेदीय उपनिषदि इदमेकं वाक्यं प्रथितं यत् तावा एताः सर्वाः ऋचः सर्वे वेदाः सर्वे घोषाः एकैव व्याहृति प्राण एव प्राणऋच इत्येव विद्यात् इति एकं वाक्यं
ऐतरेयोपनिषदि ऐतरेयारण्यके दृश्यते। एताः सर्वाः ऋचः, सर्वाः ऋचः। अनन्तरं किं वर्तते? ये सर्वे वेदाः, सर्वे घोषाः, घोषाः इत्युक्ते समुद्रघोषो भवति, शङ्खघोषो वा भवतु, एते सर्वे ध्वन्यात्मकाः अपि शब्दाः, ते एकैव व्याहृतिः, एकमेव व्याहरणं। तेषां सर्वेषां शब्दानामपि वचनम् अथवा अभिधानम् एकस्यैव विषये वर्तते। सः कः? प्राण एव। प्राणः इत्युक्ते अत्र सर्वोत्तमशक्तिः, सर्वनियामकः शक्तिः। प्रणयति सर्वम् इति प्राणः, प्रकर्षेण अनिति इति वा प्राणः। सर्वचेष्टकः यः वर्तते सः प्राणपदाभिधेयः, सः प्राण एव सर्ववेदवेद्यः, सर्वऋग्वेद्यः इत्युक्त्वा पुनः वदति प्राणऋच इत्येव विद्यात्, विशिष्य ऋचः प्राणं वक्ति प्राणं वदन्ति इति विद्यात्, ज्ञातव्यम्। अत्र वेदानाम् उक्त्या एव ऋचां सर्वेषामपि ग्रहणे सम्भवे। सर्वाः ऋचः सर्वे वेदाः इति वेदात् पृथक्तया ऋग्वेदस्य पुनर्ग्रहणं यद्वर्तते तद् ज्ञापयति वेदेषु ऋचां प्राधान्यं वर्तते इति। ऋग्वेदस्य व्याख्यानं भगवतः अत्यन्तं प्रियम्, अतितुष्टिकरं तत् अस्य, तत् ऋग्व्याख्यानम् अस्य नारायणस्य सकलदोषविदूरस्य सकलगुणार्णवस्य अतितुष्टिकरं हि, अत्यन्तम् आनन्दम्, अत्यन्तं सन्तोषम्, अत्यन्तम् अनुग्रहोन्मुखत्वं जनयति खलु। अतः अहं ऋचाम् एव व्याख्यां करोमि इति श्रीमन्मध्वाचार्यः ऋग्वेदस्य व्याख्याने प्रवृत्तः। यजुषां व्याख्याने उपनिषदादिषु व्याख्यानं चकार, कर्मनिर्णये क्वचित् व्याख्यानं चकार, परन्तु साक्षात् इषेत्वोर्जेत्वा इत्याद्यारभ्य या यजुस्संहिता दृश्यते तस्य व्याख्यां श्रीमन्मध्वाचार्यः न चकार। अत्र तेषां सर्वेषां व्याख्यानस्य मार्गदर्शनं चकार इति तु ज्ञातव्यम्। अतितुष्टिकरं यतः अतः एव ऋचां व्याख्यां करोमि इत्यारभ्य प्रथमं प्रणवस्य व्याख्यानं, ततः व्याहृतेः व्याख्यानं, ततश्च गायत्री मन्त्रस्य व्याख्यानं, तत एव पुरुषसूक्तव्याख्यानं कृत्वा तदनन्तरं ऋग्वेदस्य प्रथमसूक्तस्य व्याख्यानम् आरभते श्रीमन्मध्वाचार्यः। कुत एषः क्रमः? एवं क्रमः वर्तते। सर्वेषां शब्दराशीणां मूलं वर्तते प्रणवः। प्रणवो नाम तारः, तारो नाम ओंकारः। अकार उकार मकारात्मकः यः ओंकारः सः प्रणव तारादिशब्देन प्रकर्षेण नौति परमात्मानम् इति प्रणवः भगवत्स्तावकः इत्यभिप्रायेण तारयत्यस्मात् संसारसागरादिति तारः अस्माकं संसारसागर नौकारूपेण वर्तते प्रणवः इत्यतः तारशब्देनापि व्यवह्रियते। अयं प्रणवः सकल वेदानां बीजं, बीजमन्त्रः। यथा एकस्मात् बीजात् दोहद सहितात् जल संसिक्त जलात् बीजात् महान् वटवृक्षः जायते शाखोपशाखा सहितः, तद्वत् प्रणवाख्यात् वर्णबीजात् सर्वेपि वर्णाः उद्भूताः उद्भिन्नाः इत्यतः वेदबीजम् अथवा वेदमूलम् इति प्रणवस्य नाम। प्रणवस्य ओंकारस्य व्याख्यानरूपेण सर्वे वेदाः सन्ति। तदपि साक्षात् व्याख्यानं न। अकार उकार मकारात्मकात् प्रणवात् सर्वे वेदाः उद्भिन्नाः नाम साक्षात् नैव उद्भिन्नाः। यथा एकस्मात् वटबीजात् वटवृक्षस्य उपरि विद्यमानम् एकं पत्रं साक्षात् नोद्भिन्नं, परन्तु प्रथमतः अंकुरः, अंकुरोत्पत्तेः परं काण्डः, काण्डात् परं शाखाः, शाखासु उपशाखाः, उपशाखासु उपोपशाखाः, तदनन्तरम् अन्ते पर्णं यथा जायते तद्वत् अत्रापि प्रणवात् साक्षात् उद्भेदः अभूत् भूः भुवः सुवः इत्याकारक व्याहृतित्रयम्। पश्यत, प्रणवमन्त्रः ओंकारः, तत्र अकार उकार मकारात्मक भेदः वर्तते। एतेषाम् अवघात संयोगेन ओम इति शब्द निष्पत्तिः जायते।
तत्र अकारात् भूः इति व्याहृतिः, उकारात् भुवः इति व्याहृतिः, मकारात् सुवः इति व्याहृतिः। इत्येवम् अकार उकार मकारात्मकात् प्रणवात् भूर्भुवः स्वः इति व्याहृतेः उद्भेदः अभूत्, अभिव्यक्तिरभूत् इत्यर्थः। यतः ओंकार प्रणव ओंकारादयः एते सर्वे वर्णाः नित्याः इति शास्त्र सिद्धान्तः। वर्णानाम् उत्पत्तिः नास्ति। यद्यपि मम उच्चारणेन एते वर्णाः उत्पन्नाः इति सर्वेपि जानते, वस्तुतः वर्णानाम् उत्पत्तिर्न। वर्णः सर्वप्रदेशे व्याप्तः वर्तते। यथा आकाशः सर्वत्र व्याप्तः, तथा आकाश सूक्ष्मगुणभूतः वर्णः अपि सर्वत्र व्याप्तः वर्तते। तत्र एकः वर्णः सर्वत्र व्याप्तः न। अकारात्मकः एकः वर्णः सर्वत्र यथा व्याप्तः, इकारात्मकः वर्णः अपि सर्वत्र व्याप्तः। सर्वे वर्णाः सर्वगताः। सर्वगतानां तेषां वर्णानाम् अभिव्यक्तिः भवति उच्चारणजन्येन ध्वनिना। उच्चारणात् ध्वनयः जायन्ते। प्रत्येकम् एकैकस्य वर्णस्य व्यञ्जकाः ध्वनयः भिन्नाः एव वर्तन्ते। अकार व्यञ्जकः ध्वनिः यदा मदुच्चारणात् अस्मिन् आकाशे जन्यः भवति, सः ध्वनिः अत्र विद्यमानं वर्णम् अभिव्यनक्ति। न केवलम् अत्र विद्यमानं वर्णम् अभिव्यनक्ति, श्रोतुः श्रोत्रप्रदेशे विद्यमानम् अपि वर्णम् अभिव्यनक्ति। तेन च सः वर्णश्रवणे समर्थः भवति। इत्थञ्च वर्णाः सर्वगताः, अकार उकार मकारादयः सर्वेपि, तेषाम् उत्पत्तिरिति नास्ति, अभिव्यक्तिः। तद्यथा तमसि प्रदेशे, तमस्वति प्रदेशे घटः पटः इत्यादयः पदार्थाः भवन्ति। मया तु न दृश्यन्ते इत्येतावता तत्र घटादयः न सन्ति इति न आक्षेप्तुं शक्यते। घटादयः तत्र सन्त्येव। यदा तत्र प्रकाशः जायते, यदा अस्माभिः प्रदीपिका तत्र आनीयते, तदा प्रदीपिका दीपेन ते भाताः अस्माभिः ज्ञायन्ते खलु। तावता इदानीं घटः पटश्चात्र उत्पन्नौ इति कोऽपि व्यवहरति किम्? विद्यमानानामेव घटादीनां व्यञ्जकः भवति दीपः यथा, तद्वत् विद्यमानानामेव वर्णानां व्यञ्जकः भवति उच्चारणजन्यः ध्वनिः इत्येवं शास्त्रसिद्धान्तः वर्तते। अत एव एते मन्त्रात् उत्पन्नाः इति नोच्यन्ते, प्रभिन्नाः अथवा अभिव्यक्ताः इत्युच्यन्ते। प्रणवेन व्याहृतयः अभिव्यक्ताः। व्याहृतिभिः अनन्तरं वर्गत्रयात्मक अथवा गायत्री मंत्रे तावत् पादत्रयं वर्तते। पादत्रयात्मक गायत्री मंत्रः अभिव्यक्तः। पादत्रयात्मकात् गायत्री मंत्रात् तदनन्तरं वर्गत्रयात्मक पुरुषसूक्त मंत्रः अभिव्यक्तः। पुरुषसूक्तात् वर्गत्रयात्मकात् वेदत्रयम् अभिव्यक्तम् इत्येतत् सर्वत्र त्रित्वम् अनुवृत्तं वर्तते। प्रणवे वर्णत्रयं, तदनन्तरं व्याहृतित्रयं, ततश्च पादत्रयात्मक गायत्री, ततश्च वर्गत्रयात्मक पुरुषसूक्तं, पौरुषात् सूक्तात् उत्तरत्र वेदत्रयी उत्पन्ना। उत्पन्ना नाम अभिव्यक्ता अभूत् इति विषयः। तदर्थं ऋग्वेदस्य व्याख्यानात् प्राक् प्रणवस्य व्याख्यानम् आरभते श्रीमदाचार्यः। ओम् इति शब्दस्य कोऽर्थः? आचार्यस्य भाष्यम् एवम् आरब्धम्। ओमशेष गुणाधार इति नारायणोऽप्यसौ। ओम् इति शब्दस्य अशेष गुणाधारः इत्यर्थः। अयमेव नारायण शब्देनापि कथ्यते। नारायण इति शब्दः न केवलं रूढः, न केवलं संज्ञा, परन्तु नारायणाम् अयनं नारायणः इत्यर्थे सः यौगिकः। अरशब्दस्य दोषः इत्यर्थः सर्वत्र प्रथित एव। कोशेषु कति अरादोषाः समुद्दिष्टाः। अरशब्दः दोषवाचकः। संसार इति शब्दः अस्माभिः श्रूयते खलु। अयं संसारी। सारः, अरः नाम दोषः। सारः नाम अरेण अरैः सहितः सारः, दोषसहितः इत्यर्थः। सम्यक् सारः। स्वर्गादिषु दोषः वर्तते, परन्तु सः सारः अरसहितः, परन्तु संसारः न।
परन्तु योऽयम् अस्माकं संसारः संसरणादपि अयं संसारः अपि च अत्र विशिष्य दोषाः दुःखेषु सुखमानिनः दुःखमेव सुखम् अभिमन्यमानाः जीवन्ति इत्यभिप्रायेण अयं संसार इति शब्देन कथ्यते। तत्र यथा अरशब्दः दोषवाचकः तद्वत् अत्रापि नारायणः इत्यत्र अरशब्दः दोषवाचकः। अरविरुद्धाः नाराः भवन्ति। न इति शब्दः अत्र न तु नञ्। यदि नञ् स्यात् तर्हि अनरायणः इति भवेत्। न अश्वः अनश्वः इतिवत् अत्र न इति शब्दः नगनाकादिवत् समासः एषः। अत्र न अराः नाराः। नञः षडर्थाः प्रकीर्तिताः सन्ति। तेषु विरोधः इत्यपि नञः ये अर्थः। यथा असुराः इत्यत्र सुरविरुद्धाः असुराः भवन्ति। न तु ये न सुराः ते असुराः न भवन्ति। एवं तर्हि मनुष्याः अपि असुराः भवेयुः। सुरभेदः यदि नञः अर्थः स्यात् तत्र यथा नञ् विरोधार्थं वक्ति तद्वदत्रापि नारः नाराः इत्युक्ते दोषविरुद्धाः अर्थात् गुणाः इत्यर्थः। इत्युक्ते नाराः नाम गुणाः। नाराणाम् अयनं नाम आश्रयः यः वर्तते सः नारायणः इति कथ्यते। इत्थञ्च सकलगुणपूर्णता इत्यर्थः यः ओङ्कारस्य अस्ति स एव नारायणशब्दस्याप्यर्थः इत्येवं वदन् श्रीमन्मध्वाचार्यः ओङ्कारः नारायणवाचकः इति प्रप्रथमम् उपपादयति। तत्र कथम् ओङ्कारः सकलगुणपूर्णतां वक्ति तत्र व्याख्यानम् अस्माभिः द्रष्टव्यं भवति। अनेकधा ओङ्कारस्य व्याख्यानमस्ति। स्वयं पतञ्जलिः भाष्यकारः स्वीये भाष्ये ओङ्कारस्य व्याख्यां अकरोत्। तत्र अवप्रवेशने इति एकः धातुः प्रवेशनार्थकः। अवगति कान्ति दीप्ति इत्यादिषु प्रवेशनम् अपि अवधातोः एकः अर्थः। अवधातोः प्रवेशनार्थस्य कर्मणि यदा मनिन् प्रत्ययः भवति तदा ओम् इति शब्दः निष्पन्नः भवति। प्रविष्टः इत्यर्थः ओङ्कारस्य भवति। कैः प्रविष्टः इत्युक्ते तथा अथ कस्मादुच्यते ब्रह्मेति बृहन्तोऽह्यस्मिन् गुणाः इत्यादि योग्यतया अस्माभिः गुणैः प्रविष्टः गुणयुतः गुणपूर्णः इत्यर्थः ओङ्कारेण स्वीकर्तुं शक्यते। अन्येपि अनेके अर्थाः वर्तन्ते। अत्र ओङ्कारशब्दस्य ओम् इत्यस्य गुणपूर्णत्वम् अर्थं वक्ति श्रीमदाचार्यः। अन्यत्रापि स्वीये ग्रन्थे वदति ओतत्त्ववाची ह्योङ्कारः वक्त्यसौ तद्गुणोतताम्। अयम् ओङ्कारः भगवतः गुणपूर्णतां वक्ति यतः ओङ्कारः ओतत्त्ववाची नाम गुणैः प्रविष्टत्वम् ओङ्कारः वक्ति गुणपूर्णतां वक्ति इति। अस्तु ओमिति को धातुः इत्यादि पृच्छन् पतञ्जलिः अपि ओङ्कारस्य गुणपूर्णतामेव पूर्णतां वक्ति। कैः पूर्णताम् इति तु योग्यतया ग्राह्यं। यथा हरः इति शब्दस्य अर्थः इदानीम् उक्तः। हरः नाम हरति इति हरः। एवं तर्हि चोरोऽपि हरः भवितुमर्हति। परन्तु रुद्रवाचकः अयं शब्दः न चोराद्यर्थं नाम धनहारः धनहरः इत्यर्थं न वदति। परन्तु संहारकर्तृत्वं वा अथवा तस्य नामस्मरणमात्रेण पापाद्यपहर्तृत्वं वा यथा योग्यतया वक्ति तद्वत् गुणैः पूर्णः ओम् इत्युच्यते। गुणैः ओतः यत्र गुणाः ओतप्रोताः सः ओङ्कारशब्दाभिधेयः भवति। यद्यपि ओम् नाम गुणपूर्णः गुणपूर्णत्वेन हेतुना ओमित्याक्रियते इति भगवतः ओङ्कार इत्यपि नाम वर्तते। अस्तु ओम् अशेषगुणाधारः इति नारायणोऽप्यसौ नारायणशब्दस्याप्ययमेव अर्थः। इतः परम् अ उ म इति अकार उकार मकारात्मक ओङ्कारात् प्रभिन्नाः भवन्ति भूः भुवः सुवः इति व्याहृतित्रयम्। तस्य अर्थः कः इदं दृष्ट्वा अनन्तरं गायत्र्याद्यर्थः सम्प्रति मास्तु। साक्षात् अस्माभिः वेदभाष्यस्य विषये प्रवेशः कर्तव्यः। परन्तु प्रणवव्याहृतेः परं वेदं प्रति वयं प्रविशामः। भूः भुवः सुवः इति व्याहृतित्रयं लोकविज्ञातं वर्तते।
यतः सर्वत्र आहुतिदाने ओम भू स्वाहा भुव स्वाहा स्वस्वाहा इति आहुतिदानं क्रियते। अपि च अस्माकं मुखं यदा पश्यामः तत्र वदनं वदनम् इत्युक्ते उच्यते अनेनेति वदनम् इदम् हास्यं वदनम् इत्युच्यते, न तु आङ्ग्लभाषायां फेस् इति यदुच्यते तत्र वदनशब्दः अस्माभिः न प्रयुज्यते, उच्यते अनेन। अस्यन्ति शब्दाः अस्मादिति हास्यम् अस्माकं वदनं। नासिका तथा चक्षुः येषु भूः भुवः सुवः इति चिन्तनं क्रियते तान्त्रिकैः। भूः अग्निः भूरग्नये भुवो वायवे सुवः आदित्याय इति तत्र देवतात्रयमपि चिन्त्यते। भुवि अग्निः तिष्ठति, भुवर्लोके वायुः चलति, स्वर्लोके आदित्यः सञ्चरति। अत्रापि चक्षुषि आदित्यः अभिमानी रूपेण तिष्ठति, वायुः नासिकायाम् अन्तः बहिः प्राणापानादि रूपेण चलति, मुखे तावत् वाग्देवता अग्निः तिष्ठति इत्येवं क्रमेण अग्निवायुरादित्यश्चेति अग्निर्वायुरादित्यश्चेति देवतात्रयं भूर्भुवः स्वः इति व्याहृतित्रय प्रतिपाद्यम् इति लोकप्रसिद्धम्। यथा व्याहृतित्रय प्रतिपाद्यम् इदं त्रयं रूपत्रयवान् भगवान् नारायणापि वेदत्रय प्रतिपाद्यः। अत्र श्रीमन्मध्वाचार्यस्य इदं वैशिष्ट्यं यत् सनस्य बहिष्कारं निराकरणं च अनेके पाश्चात्याश्चक्रुः इति वयं शृणुमः। अनेक देवतावादः एव येषु शास्त्रेषु विद्यमानः महान् दोषः इति ते अनेकं ग्रन्थम् अपि व्यरचयन् इत्यपि शृणुमः। परन्तु अनेक देवतावादे एकदेवतावादः अपि अस्ति इति अवश्यम् अस्माभिः ज्ञातव्यम्। अन्यथा तु ऋग्वेदस्य पठनं कर्तुमेव अशक्यम्। कुत इत्येत् परस्पर व्याहतिः श्रूयते। एकत्र निशुसि ईदगणपते गणेशु त्वामाहुः विप्रतमं कवीनां गणेशु त्वां विप्रतमम् आहुः। न केवलं प्रकृष्टतमम् आहुः, विशिष्ट विप्रतमं सर्वश्रेष्ठमाहुः नरुते इति गणपतेः सर्वोत्कृष्ट। अन्यत्र वेदं गच्छामश्चेत् इन्द्रः एव सः श्रेष्ठः। इन्द्रः विश्वस्मादिन्द्र उत्तारः, विश्वस्माद् इन्द्र एव उत्तरः, तस्माद् उत्कृष्टः अन्यः नास्ति इति इन्द्रसूक्तम् इन्द्रस्य सर्वोत्कर्षं वक्ति। हिरण्यगर्भसूक्तं पश्यामश्चेत् हिरण्यगर्भः सावर्तत अग्रे हिरण्यगर्भः एव आसीत्, कस्मै देवाय हविषा विधेम, तादृशाय हिरण्यगर्भाय वयं हविषा यज्ञादिकर्म कुर्मः इति हिरण्यगर्भस्यैव सर्वश्रेष्ठता। रुद्रसूक्तं पश्यामश्चेत् एको रुद्रो न द्वितीया यतस्थे, एक एव रुद्रः आदौ आसीत्, सः सर्जनं तस्मिन् सिसृक्षा समजायत, यदा सिसृक्षा अजायत तदा सः सर्जनार्थं द्वितीयाय अन्यस्मै निरीक्षणं न चकार, स्वयमेव सृष्ट्यादिकं चकार इति रुद्रस्य श्रेष्ठत्वं रुद्रसूक्तं प्रतिपादयति। ये अग्निसूक्तं पश्यामश्चेत् अग्निरेव सर्वोत्कृष्टः। एवं तर्हि एतेषु देवेषु सर्वोऽपि श्रेष्ठः इत्युक्ते कथं निर्णयः? एकस्मिन् राज्ये सर्वोऽपि राजा भवितुं किमर्हति? तत्र मार्गद्वयमस्ति। यदा सर्वेऽपि श्रेष्ठाः तदा एवं वा चिन्तनीयम्, एवं वा चिन्तनीयम्। कथमिति? सर्वेऽपि अभिन्नाः, अनेकाः देवताः एव न सन्ति, परन्तु तत्तच्छब्दाभिधेयः एक एव देवः वर्तते, अन्ये देवाः न सन्त्येव इति एकः मार्गः अस्ति। एतेषां
तत्र प्रतिपादितः श्रीमन्नारायणः एक एव। गणपतिशब्दप्रतिपाद्यः हिरण्यगर्भशब्दप्रतिपाद्यश्च एक एव इति एवं ज्ञातुं शक्यते। ततश्च मार्गद्वयम्, अन्ये देवाः एव न सन्ति, सर्वशब्दाभिधेयः एक एव इति एकः मार्गः। अन्यः मार्गः, अनेके देवाः सन्ति परन्तु तैः मन्त्रैः प्रतिपाद्यः। अग्निशब्दाभिधेयः, अन्यत्र रुद्रशब्दाभिधेयः, अन्यत्र हिरण्यगर्भशब्दाभिधेयश्च एक एव देवः वर्तते। तस्य सेवकरूपेण परिवाररूपेण अन्ये अनेके पृथक् पृथक् देवाः वर्तन्ते इत्येषः अन्यः क्रमः वर्तते। येषु क्रमेषु एतादृश विविध प्रकारे प्रकारद्वये श्रीमन्मध्वाचार्यस्य पन्थाः अयमस्ति। सर्वशब्दाभिधेयः एकः सर्वोत्तमः देवः वर्तते। तस्यैव एको रुद्रो न द्वितीयायतस्थे इत्यत्र रुद्राभिधेयता, हिरण्यगर्भः इत्यत्र हिरण्यगर्भपदाभिधेयता, निषुसीदगणपते इत्यत्र गणपतिशब्दाभिधेयः अपि स एव, विश्वस्माद् इन्द्रः उत्तरः इत्यत्र इन्द्रशब्दाभिधेयः अपि स एव। परन्तु इन्द्रः इति अन्यः देवः अस्ति, अग्निः इति अपरः पुरुषः वर्तते, हिरण्यगर्भः इति ब्रह्मा परमेष्ठी अपरः वर्तते एव, रुद्रः पञ्चमुखः रुद्रः अपरः वर्तते एव। परन्तु एको देवः सर्वभूतेषु गूढः, सर्वव्यापी सर्वभूतान्तरात्मा इति उपनिषद् वाक्यम् अनुसृत्य सर्वेषु देवेषु अंतर्यामितया एकः देवः वर्तते। अयं न नूतनः क्रमः, मध्वाचार्यात् प्रागपि एषः क्रमः आसीत्, परन्तु क्वचित् दर्शनान्तराणां प्रभावेण विस्मृतः अपि आसीत्। यतः अनुक्रमणिका ग्रन्थेषु अपि ऋग्वेदस्य प्रत्येकं सूक्तानां का देवता इत्यादि निरूपण अवसरे प्रत्येकं देवतानां निरूपणं कृत्वा अन्ते इदं वाक्यम् अनुक्रमणिका ग्रन्थेषु दृश्यते यत् एको वा महानात्मा देवता सर्वासां ऋचां सर्व सूक्तानाम् अपि एकः महान् आत्मा देवता इति वा इति तत्र वैकल्पिकमार्गः प्रदर्शितः। एतस्य प्रभावः कः? सर्वशब्दाभिधेयः एकः देवः वर्तते। तावा एताः सर्वा ऋचः सर्वे वेदाः सर्वे घोषाः एकैव व्याहति प्राण एव इत्यादि मन्त्रम् अनुसृत्य अथवा नामधा एक एव सर्वेषां नाम्नां धर्ता एक एव वर्तते इति औपनिषदं वाक्यम् अनुसृत्य अथवा सर्वाणि नामानि यमाविशन्ति तं वै विष्णुं परममुदाहरन्ति। अत्र विष्णु शब्दः वर्तते इति महत्त्वम्। सामान्यतः उपनिषत्सु देवानां नाम न भवति, केवलं विशेषणानि भवन्ति अथवा यच्छब्दो वा तच्छब्दो वा भवति। यो देवानां नामधा एक एव इत्यत्र यच्छब्दः वर्तते सः कः, विष्णुर्वा रुद्रो वा इति तत्र नास्ति। परन्तु अत्र नामानि सर्वाणि यम् आविशन्ति, इंद्र हिरण्यगर्भ गणपत्यादि सर्वाणि नामानि यम् आविशन्ति, आ इति उपसर्गः सम्यक् तत्तच्छब्द योगार्थस्य पूर्णत्वं यत्र वर्तते तथा सम्यक् यत्र विशन्ति तं वै विष्णुं परमम् उदाहरन्ति, तं परमं सर्वोत्तमं विष्णुम् उदाहरन्ति इति विष्णुशब्दः तस्मिन् वेदे दृश्यते इत्यतः अयं विष्णुभिदः नारायणः एव सकल वेद प्रतिपाद्यः। अतः निषुसीद गणपते इत्यत्र सर्वकर्तृत्वं गणपतेः उच्यते। अत्र गणपतिः इत्युक्ते गणानां देवगणानाम् अधिपतिः नारायणः। हिरण्यगर्भः इत्यत्र समवर्तताग्रे इति आदौ हिरण्यगर्भ एव आसीत् इति श्रूयते। तत्र हिरण्यात्मक ब्रह्माण्डं गर्भे यस्य सः हिरण्यगर्भः इति नारायण एव तच्छब्द प्रतिपाद्यः। इन्द्रः विश्वस्मादुत्तरः इत्यत्र इन्द्रशब्दः श्रूयते। इन्द्रशब्दस्तावत् इति परमेश्वर्ये इति धातुना रच् प्रत्यये सति निष्पन्नः वर्तते।
परमेश्वर्यवाचक इति धातोः निष्पन्नः इन्द्रशब्दः परम ऐश्वर्यशाली इत्यर्थं वक्ति। तादृशं परमम् ऐश्वर्यं तावत् श्रीमन्नारायणे एव वर्तते। तद्दत्तं केवलं क्षीरसागर मथनादिना श्रीमन्नारायणेन दत्तम् ऐश्वर्यं केवलं महेन्द्रे वर्तते इति कृत्वा अस्यापि इन्द्रः भवति श्रीमन्नारायणः इति अत्र इन्द्रशब्दाभिधेयः नारायणः इत्येवं यत्र अनेकेषां देवानां सर्वोत्तमत्वं प्रतिपादितम् इव भाति तत्र विद्यमानानां शब्दानां एक एव सर्वभूतेषु सर्वदेवेषु सर्वव्यापी सर्वभूतान्तरात्मा एकः एव नारायणः महानात्मा देवता वर्तते। अतः तस्यैव सर्वश्रेष्ठ्यं सर्वत्र प्रतिपादितमिति वेदानां परस्परं व्याघातः व्याहतिः नास्ति। अतः वेदानां स्पष्टार्थज्ञानम् अविरुद्धार्थज्ञानं तदा एव भवति यदा सर्वेपि वेदाः सर्वेपि शब्दाः सर्वाणि अपि नामानि एकं सर्वोत्कृष्टं परमात्मानं वक्ति इति शिरसि निधाय एव वेदेषु प्रवृत्तिः भवेत्। तदर्थम् आदौ उपोद्घात भाष्ये श्रीमन्मध्वाचार्यः सर्वशब्दाभिधेयत्वं भगवतः श्रीमन्नारायणस्य प्रतिपादयति। इत्थञ्च भूर्भुवस्वः इति व्याहृतित्रयं यद्वर्तते तस्य वाच्यः अर्थः यद्यपि अग्नि वायु आदित्याः भवेयुः। अग्नेः ऋग्वेदः वायोः यजुर्वेदः आदित्यात् सामवेदः इति वेदमन्त्रेऽपि एतेषां त्रयाणां ऋग्यजुस्साम जनकत्वं श्रूयते। ऋग्यजुस्साम जनकाः भवन्ति व्याहृतयः एताः। तथा च व्याहृतिषु एतासु अग्नि वायु आदित्य देवताकत्वं ज्ञायते। तत्तु अस्माभिः न निराक्रियते, परन्तु भूः भुवः सुवः इति शब्दः भगवतः नारायणस्य गुणवाचकः इत्यप्यङ्गीक्रियते। तदनुसृत्य श्रीमन् व्याहृतिः व्याहृतिः इति अस्य भूर्भुवस्वः इति मन्त्रत्रयस्य नाम। अतिशयेन गुणं व्याहरति इत्यनेन व्याहृतिः इति उच्यते। भगवति गुणव्याहरणात् व्याहृतयः एते। तत्र भूः इति शब्दः भगवति पूर्णत्वमेव वक्ति। पाणिनीय व्याकरणम् अनुसृत्यापि पश्यामः तत्रापि पूर्णता एव भूः इति शब्दस्य अर्थः। यतः भूसत्तायामिति धातुः यथा वर्तते भू च बहु इत्यपि प्रयोगः वर्तते। बह्वर्थकः भूशब्दः। बहु पूर्णतायां बहुशब्दः पूर्णतायामेव प्रयुज्यते इति शास्त्रनिर्णयः। इत्थञ्च भूशब्दः पूर्णतायां प्रयुक्तः भवति। अतः परमात्मा भूः इत्युक्ते परमात्मा पूर्णः इत्यर्थः। पूर्णः परमात्मा वर्तते, स एव भूशब्दस्य अर्थः। भुवः इत्यत्र पश्यता वेदानाम् अर्थकरणस्य अनेके प्रक्रमाः श्रीमन्मध्वाचार्यैः प्रदर्शिताः। तत्र वेदेषु विद्यमानानां शब्दानां क्वचित् संक्षिप्तता भवति। तस्य शब्दस्य विस्तारः अस्माभिः कर्तव्यः वेदाङ्गानि अनुसृत्य। पृक्षः इति शब्दः श्रूयते। पृक्षो वपुः पितुमान् इति वेदे। तत्र पृक्षशब्दस्य कोऽर्थः न खलु अन्यत्र कुत्रापि सः शब्दः दृश्यते। तत्र स्वतः वेदस्य अर्थकरणे विद्यमान ऋक्संहिता इति ग्रन्थं प्रदर्शयति श्रीमन्मध्वाचार्यः। पृतनाक्षयकारित्वात् पृक्ष इत्यभिधीयते इति। अत्र पृक्षः इति मुख्यप्राणस्य नाम वर्तते। कुतः? पृतनाक्षयकारी। पृतना नाम सेना, तस्य क्षयकारी नाशकः। कुरुक्षेत्रे भीमरूपेण पृतनायाः क्षयकारित्वात् पृक्ष इत्यभिधीयते एषः। तत्र पृतनाक्षयकारी इत्यत्र प्रथमशब्दस्य आद्यक्षरम् उत्तरपदस्यापि आद्यक्षरं स्वीकृत्य पृक्ष इति शब्दः निष्पन्नः। यथा आङ्ग्लभाषासु PWD इत्युक्ते पब्लिक् वर्क् डिपार्ट्मेण्ट् इति भवति खलु, तद्वत् पृक्ष इति शब्दः वेदेषु दृश्यते। तथा एव अत्र सुवः इति शब्दः।
भूः भुवः सुवः इत्यत्र भुव इति शब्दः अपि तादृशः। भू वरः, भू नाम भूतिः, वा नाम वरः, भूति वरः भुवः। भूतिः ऐश्वर्यम्, समग्र ऐश्वर्यशाली यः वर्तते सः भुव शब्देन व्यवह्रियते। भगवतः षड्गुणैश्वर्य संपन्नत्वं शास्त्रेषु उच्यते। भगवान् इति शब्दस्य अर्थः षड्गुणैश्वर्य संपन्नः। यतः भग शब्दस्य ऐश्वर्यस्य समग्रस्य वीर्यस्य यशसः श्रियः ज्ञान वैराग्ययोश्चैव षण्णां भग इतीरणा इति भग शब्दः षड्विध ऐश्वर्यं वक्ति। षड्विध ऐश्वर्यं यत्र पूर्णतया वर्तते सः भगवान् इति अभिधीयते। स एव अर्थः भुवः इति शब्दस्य। भूतिवरः ऐश्वर्येण युक्तः, ऐश्वर्यशालिषु अयमेव वरः इति कृत्वा अयं भुवः इत्यभिधीयते। अपि च सुवः, सुवः नाम यद्यपि सुशब्दः सुखवाची भवति, अपि च शोभनवाची अपि भवति। वा इति शब्दस्य एकाक्षरकोशे 10 अर्थाः प्रतिपादिताः। तत्र एकं सुखम् इत्यर्थः। अतः सु नाम शोभनम् अथवा उत्कृष्टं, वं सुखं यस्मिन् वर्तते सः सुवः भवितुम् अर्हति। अतः अत्र आचार्येण अर्थः उच्यते पूर्णः भूतिवरः अनन्तसुखः यद्व्याहृतीरितः स एव नारायणोऽप्यसौ। इत्थञ्च सुवः इति शब्दस्य अनन्तसुखः, शोभनत्वञ्च अनन्तत्वे एव भवितुमर्हति इत्यतः यस्य सुखस्य अन्तः नास्ति, यस्य सुखम् अनन्तं वर्तते, अपरिमितं वर्तते, सः सुवशब्दाभिधेयः। इत्थञ्च भूर्भुवस्वः इत्यनेन किम् अनुसन्धेयं भगवति? अयं पूर्णः, अपि च अयं समग्र ऐश्वर्य संपन्नः। किंच न केवलं बाह्य ऐश्वर्यं एतस्मिन् अयं नित्य सुख स्वरूपः, अनंत सुख स्वरूपः वर्तते। इत्येवं एतादृश गुण विशिष्टतया भगवतः अनुसंधानं निरन्तरं व्याहृति मंत्रेण अस्माभिः क्रियते चेत् ये यथा यथा उपासते तथैव भवति। एवं यथा अस्माभिः उपासनं भगवति क्रियते तादृश रूपता अस्मासु प्राप्स्यते इत्यतः अस्माकमपि आनंद रूपता नैज सुखानुभूतिः कदाचित् भवितुमर्हति। इत्थं मोक्ष प्राप्तये अस्माभिः भगवती पूर्ण गुणत्वम् एवं पूर्ण भूतिवरत्व अनंत सुखत्व उपासनं कर्तव्यम् इति प्रणवस्य व्याहृतेश्च अर्थः अस्माभिः सामान्यतः अत्र दृष्टः। सम्प्रति महान् कालः अद्य नास्ति इति कृत्वा मया साक्षात् ऋचां प्रवेशः क्रियते। तत्र अन्ये विषयाः पुनः व्याख्यानावसरे अस्माभिः दृश्यन्ते। अत्र प्रथमः मन्त्रः अग्निसूक्तम् अग्निमीळे इति मन्त्रः अत्र दृश्यते। अग्निमीळे पुरोहितं यज्ञस्य देवमृत्युजं होतारं रत्नधातामम् इति तत्र प्रथमः मन्त्रः। अग्निम् ईळे, अत्र एकः नियमः वर्तते। वेदस्य अर्थानुसन्धानम् अथवा वेदस्य पठनं, वेदस्य अध्ययनं तावत् ऋषि छन्दो देवतानां परिज्ञानेन विना न कर्तव्यम् इति। यो हवा अविदितार्षच्छन्दो दैवत ब्राह्मणेन मंत्रेण यजति याजयति अध्यापयति वा सनूनं गर्ते पद्यते प्रवामीयते इति वेदवाक्यम्। किं वक्ति? यः पुरुषः ऋषि छन्दः देवता ब्राह्मण नाम तस्य अर्थ ज्ञानम् एवं विनियोगः एतस्य ज्ञानं विना वेदाध्ययनादिषु प्रवर्तते चेत् सः गर्ते पद्यते, कुत्रापि महागर्ते पतति, प्रवामीयते, अनन्तरं सः न उत्तिष्ठति इत्येवम् उपनिषत्सु वर्तते। अविदित्वा ऋषिं छन्दो दैवतं योगमेव च योध्यापयेद् यजेद्वापि सनूनं नरके पतेत् इति स्मृतयः अपि एनमेव विषयं प्रतिपादयन्ति।
तथा च ऋष्यादिज्ञानम् अपेक्षितम्। तदर्थं श्रीमन्मध्वाचार्यैः आदौ ऋष्यादिविषये बहुविषयाः प्रतिपादिताः सन्ति। तत्र एतावदेव इदानीम् अस्माभिः ज्ञातव्यम्। सर्वेऽपि वेदाः हयग्रीवरूपिणा भगवता निःसृताः। अस्य वा महतो भूतस्य निश्वसितमेतद् यदृग्वेदो यजुर्वेदः सामवेदोऽथर्ववेदाः इत्यादि वेदाः अत्र प्रमाणानि। इत्थञ्च भगवता हयग्रीवरूपिणा परमात्मना सर्वे वेदाः निःसृताः इति सर्वेषां येषां शास्त्राणां हयग्रीवः ऋषिः। हयग्रीवमुखात् निःसृतान् वेदान् चतुर्षु मुखेषु जग्राह चतुर्मुखः ब्रह्मा। यतः एकसन्तग्राही एकवारं यदा एतेन उक्तं तदा एव समग्रं वेदं जग्राह इति कृत्वा चतुर्मुख ब्रह्मा वेदस्य द्वितीयः ऋषिः भवति। समग्रस्य वेदस्य द्वितीयः ऋषिः भवति। एतस्मात् चतुर्मुख ब्रह्मणः सकाशात् गरुडः वैनतेयः समग्रं वेदं जग्राह इति सर्वेषां वेदानाम् अपि गरुडः अनन्तरं ऋषिः भवति। वैनतेयः ऋषिः भवति। पौरुषेयाणां पञ्चरात्रादीनां सर्वेषाम् अपि शेषः अनन्तः ऋषिः भवति। यत् गरुडस्य सन्निधौ आगतः सर्वो वेदः वर्तते तदनन्तरं विभक्तः जातः। तत्र ऋग्वेदम् इन्द्रः जग्राह, यजुर्वेदं सूर्यः जग्राह, सामवेदं सामनां सोमः इति चन्द्रः जग्राह, अथर्वणां वेदानां सर्वेषामपि अग्निः तथा एक ऋषिः इति कश्चन ऋषिः तस् जग्राह। तत्र ऋग्वेदस्य सर्वस्य इन्द्रः अनन्तरं ऋषिः भवति। इन्द्रानन्तरम् अनेके ऋषयः कानश्चन मन्त्रान् ददृशुः, वेदानां दर्शनं चक्रुः। ये वेदस्य द्रष्टारः भवन्ति तेऽपि ऋषयः भवन्ति। परन्तु समग्रस्य ऋग्वेदस्य प्रप्रथमं हयग्रीवः, तदनन्तरं चतुर्मुख ब्रह्मा, ततः परं गरुडः, ततश्च इन्द्रः। एते चत्वारः ऋषयः भवन्ति। एतेषां ज्ञानेन पारत्रिकं फलं भवति। वेदार्थज्ञाने सौष्ठवं भवति। तेन वेदार्थज्ञानेन यत् पारत्रिकं प्राप्तव्यं वर्तते तत् सम्यक् प्राप्यते इत्येवं पारत्रिकं फलं वर्तते। ततः परं ये अन्ये ऋषयः वर्तन्ते तेषां ज्ञानं तु ऐहिकफलाय अपि भवितुम् अर्हति इति तेषां ज्ञानमपि अपेक्षितं भवति। तत्र ऋग्वेदस्य आरम्भे शतानां मन्त्राणां वैश्वामित्रः मधुच्छन्दाः ऋषिः भवति। अग्निमीळ इति नवर्त्यस्य सूक्तस्य वैश्वामित्रो मधुच्छन्दाः ऋषिः इति ऋषिः अस्माभिः अभिधीयते। अयं विश्वामित्रस्य पुत्रः इति कृत्वा वैश्वामित्रः इत्युच्यते। क्वचित् विश्वामित्रस्य गोत्रे समागतः इत्यभिप्रायेपि वैश्वामित्रशब्दः अस्ति। परन्तु अत्र मधुच्छन्दाः यः ऋषिः वर्तते सः विश्वामित्रस्य साक्षात् पुत्रः, अतः वैश्वामित्रः सः। अयं मधुच्छन्दाः शतानां ऋचां दर्शनं चकार इति कृत्वा अयं शतर्चिः इत्युच्यते। अत्र ऋग्वेदस्य प्रथमे मण्डले शतर्चिनां मण्डलं भवति। अत्र शतर्चि ऋषयः एव अत्र द्रष्टारः वर्तन्ते इति कृत्वा प्रथममण्डलस्य शतर्चिमण्डलम् इति नाम वर्तते। एते सर्वे ऋषयः शतर्चिनः इत्यपि व्यवह्रियन्ते। अतः शतर्चिनस्तृप्यन्तु इति अस्माभिः प्रतिदिनं प्रथममण्डलदेवतायाः तर्पणदान अवसरे मधुच्छन्दः प्रभृतयः ऋषयः शतर्चि शब्देनैव व्यवह्रियन्ते। शतर्चिनः इत्यस्य कोऽर्थः शतानां ऋचां द्रष्टारः। केवलं द्रष्टारः एते, परन्तु भवन्ति एकस्मिन्नेव अखिलेषां द्रष्टारः एते भवन्ति इति कृत्वा शतर्चिनः इति व्यवह्रियन्ते। तत्र प्रथमः वैश्वामित्रः मधुच्छन्दाः नाम ऋषिः। अयम् इदानीम् अस्माभिः व्याख्यास्यमानानां मन्त्राणाम्
अग्निसूक्तं यद् नवर्चं वर्तते तत्र नवानामपि ऋचां द्रष्टा वर्तते मधुच्छन्दाः ऋषिः। एते मंत्राः गायत्री छन्दसि वर्तन्ते। तत्र छन्दसामपि परिचयः श्रीमदाचार्यैः दीयते। सप्त छन्दांसि प्रसिद्धाः गायत्रिष्टिक अनुष्टुप् बृहति पंक्ति त्रिष्टुप् जगती नाम्ना प्रसिद्धाः वर्तन्ते। सप्त छन्दांसि सप्तसु छन्दस्सु न्यूनाक्षरं छन्दः गायत्री छन्दः। तत्र केवलं 24 अक्षराणि भवन्ति। तदनन्तरं यदि 28 अक्षराणि भवन्ति तर्हि उष्णिप् छन्दः भवति। यदि 32 अक्षराणि भवन्ति तर्हि अनुष्टुप् छन्दः भवति। एवम् अक्षराणाम् आधिक्येन छन्दोभेदः भवति। यदि 24 अक्षरा भवति तर्हि सा गायत्री भवति। अग्निमीळे इत्यादि नवर्च सूक्तं यद्वर्तते तत् समग्रं गायत्री छन्दसि एव वर्तते इति आनुकूल्यं। गायत्री छन्दः इति छन्दसः स्मरणं प्रथमं कर्तव्यम्। ऋषि छन्दो देवतानां स्मरणं। ऋषेः स्मरणं यदा क्रियते तदा शिरसः स्पर्शः कर्तव्यः इति तन्त्रशास्त्रं वदति। छन्दसां स्मरणं यदा क्रियते तदा नासिकायाः स्पर्शः कर्तव्यः अथवा मुखस्य नाम हास्यस्य स्पर्शः कर्तव्यः इति तन्त्रशास्त्रं वदति। देवतायाः स्मरणं यदा क्रियते तदा हृदयस्पर्शः कर्तव्यः इति तन्त्रशास्त्रस्य नियमः वर्तते। ऋषिर्गुरुत्वात् शिरसैव धार्यः छन्दोक्षरत्वात् रसनागतं स्यात् हृदावगन्तव्यतया सदैव हृदि प्रतिष्ठा मनुदेवतायाः इति। ऋषिः अस्य ग्रन्थस्य अध्ययन काले अस्माकं गुरुसदृशः। अग्निमीळे इति सूक्तम् अस्माभिः अधीयते चेत् तस्य द्रष्टा यः ऋषिः सः अस्माकं गुरुः भवति। अतः गुरुः शिरसा एव धार्यः भवति। गुरोः पादचरणयोः मध्ये मम शिरः स्पृष्टः, पादचरणयोः मम शिरः पतितं वर्तते इति स्मरणाय गुरोः शिरसि स्पर्शः कर्तव्यः स्मरणकाले। एवं यदा छन्दः अस्माभिः उच्यते तदा नासिकायाः अथवा मुखस्य स्पर्शः। कुतः? छन्दः अक्षरत्वात् रसनागतं स्यात्। अत्र छन्दः इत्युक्ते छन्दसः अभिमानिनी देवता अस्माभिः स्पर्तव्या भवति। गायत्री छन्दसः अभिमानिनी अग्निभार्या स्वाहा। एवं प्राणस्य पत्नी भारती देवी अपि गायत्री छन्दसः अभिमानिनी वर्तते। अत्र स्वाहा या अग्निभार्या वर्तते सा छन्दसः अभिमानिनी। सा अस्माकं रसनायाम् उपविश्य अस्माकं रसनायां स्पष्टतया उच्चारणं मन्त्रस्य यथा स्यात् तथा शक्तिं प्रददातु इति स्मर्तुम् अत्र नासिकायाः अथवा मुखस्य स्पर्शः कर्तव्यः। साक्षात् रसनायाः स्पर्शः नास्ति। रसनायाः सन्निधौ नासिकायाः स्मरणं कृत्वा रसनायां तिष्ठतु सा देवता इति चिन्ता क्रियते चेत् तत्र देवता तिष्ठति इति तन्त्रशास्त्रस्य क्रमः। तदनन्तरं हृदि प्रतिष्ठा। मन्त्रस्य देवता अग्निमीळे इत्यादि मन्त्राणाम् अग्निः एव देवता। सः अग्निः अस्माकं हृदये स्थित्वा मन्त्रकाले ध्येयः भवेत् इत्यभिप्रायेण हृदये देवता प्रतिष्ठार्थं हृदि स्पर्शः क्रियते। अतः मन्त्रः तन्त्रः इति द्वयं भवति कर्मणि। मन्त्रः इत्युक्ते उच्चार्यमाणः भवति। तन्त्रम् इत्युक्ते अस्माकम् अवयवचेष्टा भवति। अग्निमीळे इत्यादि नवर्चस्य सूक्तस्य वैश्वामित्रो मधुच्छन्दाः ऋषिः इति यदुच्चारणं सः मन्त्रः। तदा शिरस्पर्शः यः क्रियते तत्तन्त्रं भवति। गायत्री छन्दः इति मन्त्रः। तदा नासिकायाः स्पर्शः यः क्रियते तत्तन्त्रं भवति। एवं मन्त्रलोपोऽपि न भवेत्, तन्त्रलोपोऽपि न भवेत्। मन्त्रलोपः तन्त्रलोपश्चेति द्वयमपि प्रायश्चित्ताय भवति। अतः अस्माभिः प्रायश्चित्तं न कर्तव्यं। पापमेव न कर्तव्यम् इत्यभिप्रायेण तत्र ऋषिः छन्दः देवता इति वचनकाले शरीरस्पर्शः कर्मसु कर्तव्यम्।
अध्ययनादिषु स्मरणं ज्ञानं च अपेक्षितम् इत्यतः मधुच्छन्दाः अत्र ऋषिः, गायत्री एव छन्दः, अपि च अग्निनामा परमात्मा नारायणः देवता। अत्र सर्वोऽपि वेदः नारायणं वक्ति इति प्रधान दृष्ट्या खलु श्रीमध्वाचार्यस्य भाष्यं प्रवृत्तं वर्तते। एकदेवता प्रतिपादकत्वं यदा शास्त्रेषु एव सिद्धं तदा तस्मिन् एषः मन्त्रः कथं प्रवर्तते इति ज्ञापयितुम् एषा व्याख्या वर्तते। तत्र प्रथमं मन्त्रं पश्यामः। अग्निम् ईळे, पुरोहितं यज्ञस्य देवं ऋत्विजं, होतारं रत्नधातमम् इति मन्त्रः। गायत्री छन्दसि विद्यमान त्रिपदा गायत्री। अग्निमीळे पुरोहितम् इति प्रथमपादः, यज्ञस्य देवमृत्विजम् इति द्वितीयः पादः, होतारं रत्नधातामम् इति तृतीयः पादः। अत्र विद्यमानाः शब्दाः अस्माकं परिचिताः एव। अग्निम्, अग्निनामानम्, ईळे अयं न प्रसिद्धः, यतः ईडे इति लोकप्रसिद्धः धातुः वर्तते। ईडस्तुतौ इति धातुः, ईडे, ईडाते, ईडिरे इति लिटि ईडे इति रूपं निष्पद्यते। अथवा ईडते, ईडेते, ईडन्ते, ईडसे, ईडेते, ईडद्वे, ईडे, ईडावहे, ईडामहे इत्यपि उत्तमपुरुषे एकवचने अहम् अग्निम् ईडे, अहं भगवन्तम् अग्निनामानं स्तौमि इत्यर्थः। परन्तु अत्र ईडे इति नास्ति, ईळे इत्यस्ति। अयं च वैदिकप्रयोगः। सामान्यतः लोकप्रयोगे लकारः नास्ति। मङ्गलं भगवान् विष्णुः, मङ्गलं मधुसूदनः इत्यत्र लकारः दृश्यते। क्रतुः सुदर्शनः कालः इत्यत्र लकारः एव वर्तते। लकारः लोकप्रयोगे पाणिनीयव्याकरणं यदि अनुसरामः तत्र नास्ति। परन्तु वेदेषु लकारः श्रूयते। स च लकारः आदेशवर्णः। कस्य आदेशः? डकारस्य आदेशः लकारः। ईडे इत्यत्र डकारस्य लकारः आदेशः। स च कदा भवति इत्युक्ते डकारस्य पूर्वत्रापि यदा स्वराक्षरं भवति, नाम अचुवर्णः भवति, उत्तरत्रापि यदा अचुवर्णः भवति, तत् अजिमध्यस्थस्य अचुमध्यस्थस्य डस्य लः प्रायेण बहुलं सर्वत्रापि एषः न भवति। उत्तरत्र ईड्यः इति भवति। ईड्यः इत्यत्र उत्तरत्र अचुवर्णः नास्ति इति कृत्वा डकारस्य लकारः न भवति। क्वचित् ईडे इति प्रयोगः अपि वेदे भवितुम् अर्हति। अयं लकारः नित्यः न भवति, परन्तु सः संभावनया, नाम प्रायशः 99% इत्युच्यते खलु, तद्वत् प्रायशः प्रतिशतं 90 प्रदेशेषु अचुमध्यस्थस्य डस्य लकारः भवति इति नियमः। अतः ईडे इत्येतत् ईळे इति वेदेषु प्रयुज्यते। अतः ईळे नाम स्तौमि, ईडे इत्यर्थः। अत्र अचुमध्यस्थस्य डस्य लः स एव यदि महाप्राणे भवति ढ दृढा इति भवति, तत्र हृळः, हकारस्य उपरि लकारः। दृळ्लाचित् इति प्रयोगः वेदेषु भवति। दृढाचित् इति तस्य अर्थः अस्माभिः ज्ञातव्यः भवति। अग्निम् ईडे, ईळे। अग्निः नाम कः इति प्रश्नः भवति। अग्निः इत्युक्ते अस्माकं भाषया चुल्यां वा यज्ञकुण्डे वा यः वर्तते सः अग्निः। प्रज्वलति यः सः अग्निः। यत्र पाकः क्रियते सः अग्निः। यश्च दाहकः यश्च शोषकः सः अग्निः इति सामान्यतः ज्ञायते। परन्तु स्थूलरूपेण अग्निः नाम सः। सूक्ष्मरूपेण पश्यामश्चेत् अग्निः नारायणः भवति। कुतः पश्यामः? वेदेषु रूढः शब्दः इति सामान्यतः नास्त्येव। सर्वत्रापि योगं कृत्वा एव अर्थः ज्ञातव्यः। यतः वेदाङ्गानि अनुसृत्य खलु वेदस्य अर्थः कर्तव्यः। वेदाङ्गेषु निरुक्तमार्गः एकः। निरुक्तं वक्ति यास्कः स्वयं निरुक्ते वक्ति सर्वत्रापि निर्वचनं कर्तव्यम् इति। निर्वचनम् अकृत्वा वेदस्य अर्थः न कर्तव्यः इति सः स्वयं वक्ति।
अतः अत्र निर्वचनेन अग्निशब्दः परमात्मानं वक्ति। अग्नि इत्यत्र अग नि इति शब्दद्वयं वर्तते। अग इत्यत्र पदद्वयं पुनः वर्तते, न गच्छति इत्यगः। इदानीं गः इत्यस्य कोऽर्थः? अस्माभिः स्पष्टं ज्ञायते अग्निशब्दस्य अर्थः गच्छति इति गः। यः गमनशीलः सः गः भवति, यः गमनशीलः न भवति न गच्छति इत्यगः भवति। अत एव पर्वतानाम् अग नगादि शब्दाः व्यवहारे वर्तन्ते खलु। अगः नाम न चलति इत्यर्थः, अचलः अगः भवति। अगं नयति इति अग्निः। यः अचलः वर्तते तस्यापि यः चालकः, या चालकशक्तिः, सा शक्तिरेव अग्निशब्दस्य अर्थः। इदानीम् अस्माभिः अयम् अनलः यः वह्निः चुल्याम् अथवा कुण्डे वर्तते सः किमर्थम् अग्निः इत्युच्यते इति स्पष्टं ज्ञायते। यतः सः यस्य चलनं नास्ति, यः अगः वर्तते तं नयति, नाम तस्मिन् चलनं जनयति, अतः सः अग्निः भवति। पश्यत, एकस्मिन् पात्रे जलं स्थापयतु, जलस्य स्वतः चलनं नास्ति, पात्रे स्थिरः तिष्ठति, सः अचलः सन् तिष्ठति। यदा तस्य पात्रस्य अधः अग्निस्पर्शः भवति तदा तज्जलम् उपरि अधः इति चलति, तस्य क्वथनं भवति, चलनं जायते। चलनानन्तरं पुनः अग्निस्पर्शः अधिकः यदि भवति तर्हि जलं तत्पात्रात् उपरि गच्छति, धूमरूपेण अथवा तस्य अनिलरूपेण तज्जलमेव उपरि गच्छति। तथा च जलस्य चलनम् अग्निना अचलस्य अगस्य जलस्य चलनं एतेन जातम् इति अगान् वारीणि चालयति इति अग्निः भवति, नयति इति अग्निः भवति, एषः वैश्वानरः। परन्तु वस्तुतः अयमपि अग्निः यः जलस्य चालकः सोऽपि स्वतः अचल एव, यतः जडः सोऽपि। जडभूतस्य तस्य अग्नेः ज्वलनरूपः यः स्वभावः सः तत्र स्थितस्य अग्निपुरुषस्य, अग्निनाम देवतायाः शक्तिः। तथा च अग्निशब्दस्य जड अन्तस्थिता देवता, अग्निदेवता अर्थः भवति, अग्निपुरुषः अर्थः भवति। परन्तु सोऽपि अग्निः पुरुषः यः वर्तते सः स्वयं चलनशीलः न भवति, सोऽपि अग एव। तस्य अग्नेः नयनं चलनं भवति प्राणसकाशात्। पश्यत, अग्निः ज्वलति, परन्तु निर्वातप्रदेशे अग्नेः ज्वलनं किं भवति? वातस्य नाम वायोः अग्निसखत्वम् अस्माभिः व्यवह्रियते। अग्निसखः वायुः इति, नाम वायुः नास्ति चेत् अग्नेः ज्वलनं नास्ति, अग्नेः चलनं नास्ति। तथा च अग्नेः अपि यः चलनकर्ता, अगस्य अग्नेः नयनं येन भवति तादृशः प्राणः प्राणाग्निः इति अभिधीयते। प्राणाग्निसूक्तम् इत्येव ऋग्वेदे बलित्था इत्यारभ्यमाणः वर्तते। तथा च अग्निः प्राणः भवति, अगान् सर्वान् नयति। अस्मच्छरीरम् अगं, स्वतः जडस्य अस्य चलनं नास्ति, परन्तु अत्र यदा श्वासोच्छ्वासौ भवतः तदा अत्र चलनं जायते। तथा च वायुः अग्निः अगस्य अस्य नेता वर्तते, परन्तु वायुरपि केन चलति? तेन विना तृणमपि न चलति। मुख्यप्राणस्यापि चालकः वर्तते, सर्वप्रणेता भगवान् नारायणः इति कृत्वा नारायण एव मुख्यतः अथवा परममुख्यतः परममुख्यवृत्त्या अग्निशब्दाभिधेयः भवति। इत्येवं श्रीमदाचार्यस्य व्याख्या वर्तते। अग्निः नाम अगनेतृत्वात् अग्निः, अगानाम् चलनरहितानाम् अग्निशब्दाभिधेयः। इदानीं स्पष्टं ज्ञातं, यदा वयं लोके किमपि चलनं न भवति, यः कोऽपि आत्मा स्वीयं कर्म कर्तुं न समर्थः अग्निं वयं ज्ञातुं शक्नुमः। भगवान् अग्निः नाम सर्वप्रेरकः, स्वस्य सन्निधानं विना अन्यत् किमपि चलितुमपि न शक्नोति। तादृशः सर्वचालकः सर्वप्रेरकः भगवान् इति अग्निशब्दस्य अर्थः।
परन्तु अग्निसूक्तस्यैव ऋग्वेदे प्राथम्यं कुतः इति शङ्का अवशिष्टा भवति। कुतः अग्निसूक्तं प्रथमं जातं, विष्णुसूक्तस्य वा वायुसूक्तस्य वा प्राथम्यं कुतो नास्ति? तत्र भगवान् नारायणः अग्निनाम्ना प्रथमं पूज्यः भवति। भगवान् नारायणः सर्वनामा वर्तते। अग्निनाम्ना प्रतिपाद्यः अग्न्यन्तर्यामी अग्निनामकः कश्चन नारायणस्य किंचन नारायणस्य रूपम् अस्माकं शिरसि धर्तव्याः ध्येयाः भवन्ति। यतः समग्रस्य भाष्यस्य ग्रहणे इदं मुख्यं किमस्ति, भगवान् सर्वरूपः विश्वरूपः। भगवान् विश्वरूपः इत्यस्य कोऽर्थः, सर्वस्मिन् वस्तुनि तत्तद्रूपेण भगवान् प्रविष्टः। तद्वस्तु भगवतः आधारः अपि भवति, भगवता प्रेर्यम् अपि भवितुमर्हति। सर्वत्र भगवान् संस्थितः, अन्तर्बहिश्च तत्सर्वं व्याप्य नारायण स्थितः। इत्थञ्च इन्द्रः नाम कश्चन देवः वर्तते। सर्वेषाम् अग्न्यादीनां नियामकः इन्द्रो नाम देवेन्द्रः कश्चन देवः। पुरन्दरः इति तस्य नाम, सः इन्द्रः देवेन्द्रः। तस्मिन् इन्द्रे इन्द्रनाम्ना भगवतः सन्निधानम् अस्ति। तस्मिन् विद्यमानः भगवान् इन्द्रनामाभिधेयः। इन्द्रनाम्ना अभिधेयः कश्चन किंचन भगवतः रूपं वर्तते। तच्च रूपम् इन्द्रान्तस्थितं वर्तते। इन्द्रः अन्यः, तत्र अन्तस्थितः इन्द्रनामा परमात्मा नारायणः अपरः। एवमेव अग्निपुरुषः आङ्गिरसः अग्निपुरुषः एकः देवः। तस्मिन् अग्नौ प्रविष्टं यद् भगवतः रूपम् अग्निनामकं तद् अन्यत्, तत्र प्रविष्टं तद् अग्निनामकं भवति। चतुर्मुख ब्रह्मणि अन्तस्थितं भगवतः ब्रह्मरूपं वर्तते। ब्रह्मणि ब्रह्मरूपोऽसौ शिवरूपी शिवे स्थितः, पृथगेव स्थितो विष्णुः। तथा च शिवे शिवनाम सर्वः शिवस्थाणुः इति विष्णुसहस्रनाम्ना प्रतिपाद्यः शिवनाम भगवान् विष्णुः शिवान्तस्थितः वर्तते। ब्रह्मकृत् ब्रह्मा इति विष्णुसहस्रनाम नाम्नि विद्यमान ब्रह्मशब्दाभिधेयः ब्रह्मणि अन्तस्थितः ब्रह्मा इति नाम्ना प्रतितः भगवतः रूपविशेषः वर्तते। एवं अग्न्यन्तस्थितः देवः कः इत्युक्ते अग्निनामा परमात्मा इति वक्तव्यम्। अग्निनामा परमात्मा अग्न्यन्तस्थितः वर्तते। अयम् अग्निनामा यः परमात्मा सः प्रथमं पूज्यः वर्तते। अग्निशब्दस्य सोऽपि एकः अर्थः, अग्रपूज्यत्वाद् अग्निः इति। अग्निशब्दस्य अग्रपूज्यत्वम् अर्थः तदपि उक्तं श्रीमदाचार्यैः प्रारम्भे एव भाष्ये उच्यते, अग्र एवाभिपूज्यताम्। अग्रे एव अभिपूज्यताम् अग्निशब्दः नारायणे वक्ति इति। तत्र अग्रपूज्यः अग्रशब्दात् कर्मण्यर्थे निप्रत्यये जाते रेफस्य लोपे जाते अग्निशब्दः निष्पाद्यते। व्याकरणानुसारं संपूर्णतया निष्पादयितुं न शक्यते, यतः रेफलोपविधायकं सूत्रं किमपि व्याकरणे नास्ति। तत्र निरुक्तमार्गः अस्माभिः अनुसर्तव्यः। पञ्चविधं निरुक्तं सर्वैः विज्ञातं। पञ्चविधं निरुक्तं वर्णागमः वर्णविपर्ययश्च द्वौ चापरौ वर्णविकारनाशौ धातोस्तदर्थातिशयेन योगः तदुच्यते पञ्चविधं निरुक्तम् इति यास्कस्य निरुक्तशास्त्रस्य आदावेव चिन्तनं क्रियमाणं वर्तते। तत्र वर्णविपर्ययः वर्णलोपः इति निरुक्तक्रमः। तत्र रेफस्य लोपः भवति, नि इति प्रत्ययः व्याकरणे एव वर्तते, सः आगच्छति। तथा च अग्निः निष्पद्यते। अग्र एव पूज्यत्वम् अग्निशब्दः वक्ति। अयमेव अग्रे पूज्यः इति अग्निशब्दः वक्ति इति भाष्यस्य क्रमः वर्तते। तत्र अयमेव इत्यर्थः अग्निशब्दे कथं लब्धः? तत्र स्वरस्याप्यर्थः अस्ति इति एकः विशेषः। सामान्यतः वेदभाष्यकाराः वेदार्थकरणे उदात्त अनुदात्त स्वरित प्रचयादीनां स्वराणां प्रयोजनं नास्ति, गानार्थं स्वराः उपयुज्यन्ते इति वदन्ति। परन्तु श्रीमन्मध्वाचार्यस्य योगदानम् इदं शिरसि दत्तव्यं, यत् स्वराः अपि न व्यर्थाः।
तेषामप्यर्थः वर्तते। तत्र दार्ढ्यमेवानुदात्तार्थः उदात्तस्योच्यतार्थता इत्येवं भाष्यस्य आरम्भे आचार्यः दार्ढ्यम् एव अनुदात्तस्य अर्थः इदमेव इत्यर्थे अनुदात्तप्रयोगः वर्तते इति ज्ञापयति। न केवलं वेदेषु लोकेपि अनुदात्तस्य अर्थः दार्ढ्यं खलु। इदं कर्म केन कृतम् इति पृच्छामि तदा एषः वदति न मया कृतं तेन कृतम् इति वदति। तं पृच्छामः केन कृतं भोः इदं कर्म? मया कृतम् इति सः वदति। त्वया एव कृतं वा इति पुनः पृच्छामश्चेत् मया एव इति मकारस्य अनुदात्तस्वरं संस्थाप्य सः वदति अहमेव अकरवम् इत्यवदति। तत्र अहम् इति अकारस्य अनुदात्तस्वर श्रवणेन किं ज्ञायते? दार्ढ्यं ज्ञायते। तथा च सामान्यतः यत्र यत्र दार्ढ्यम् अपेक्षितं तत्र सर्वत्रापि अस्माकं लोकव्यवहारे अपि अनुदात्तस्वरस्य प्रयोगः अस्ति। सः अर्थ एव वेदेषु। अग्निमीळे पुरोहितम् इत्यत्र अग्निमीळे अग्निशब्दे अनुदात्तस्वरः श्रूयते। अग्निमी उत्तरत्र ईळे इत्यत्र स्वरितस्वरः तत्र उदात्तश्रवणमस्ति परन्तु स्वरितस्वरः तत्र श्रूयते। अत्र अग्निम् इति अनुदात्तस्वरः एवकारं नाम दार्ढ्यं वक्ति। अग्रे एव अभिपूज्यः अयमेव अग्रे अभिपूज्यः इति दार्ढ्यज्ञापनं स्वरेण क्रियते। तस्य ज्ञापनाय भाष्यकारः अग्निशब्दः किं वक्ति? अग्र एवाभिपूज्यताम् इति भाष्ये लिखति। एव शब्दस्य प्रयोगस्य इदं प्रयोजनम् अत्र विद्यमान अनुदात्तस्वरस्य दार्ढ्यम् अर्थः इति ज्ञापनम्। अस्तु, तथा च अग्निमीळे अयं नारायणः अग्निस्थः सः अस्य सर्वस्यापि प्रपञ्चस्य चेष्टकः अगानाम् अचलानाम् एतेषां स्वीय सन्निधानेन चालनं प्रददाति। अपि च अयम् अग्निस्थस्तन् आदावेव पूज्यः वर्तते। तादृश अग्रे एव अभिपूज्यः श्रीमन्नारायणः तम् ईडे अहं तं स्तौमि, तस्य स्तोत्रं करोमि। किमिति स्तोत्रं करोमि? पुरोहितं यज्ञस्य देवं ऋत्विजम्। अयं पुरोहितः, अस्य भगवतः एकं नाम पुरोहितम्। अत्र पश्यता अग्निम् इत्यस्य विशेषणचतुष्टयम् उत्तरत्र दृश्यते। अग्निम् ईडे कीदृशम् अग्निं? पुरोहितं, यज्ञस्य देवम्, अनन्तरं ऋत्विजम्, अनन्तरं होतारम्, अनन्तरं रत्नधातमम् इति पञ्च विशेषणानि अत्र दृश्यन्ते। पञ्च अपि विशेषणानि द्वितीया विभक्त्यन्तानि, अतएव द्वितीयान्त विशेष्यस्य अग्निम् इत्यस्य विशेषणानि तानि। सामान्यतः वेदे सर्वत्र पश्यामः, श्रीमन्मध्वाचार्यः भाष्यान्ते वदति वेदेषु विशेषणानि भवन्ति चेत् एकस्मिन् मन्त्रे चत्वारि वा भवन्ति पञ्च वा भवन्ति विशेषणानि। यत्र चत्वारि विशेषणानि भवन्ति तत्र भगवतः रूपचतुष्टयस्य चतुर्व्यूहस्य अनुसन्धानं कर्तव्यम्। वासुदेव संकर्षण प्रद्युम्नानिरुद्धाख्य भगवतः रूपचतुष्टयस्य चिन्तनं तत्र कर्तव्यम्। एकैकं विशेषणं भगवतः एकैकं रूपं वक्ति इति अनुसन्धानं कर्तव्यम्। यत्र तु विशेषण पंचकं भवति तत्र पंचरूपस्य भगवतः वासुदेव संकर्षण प्रद्युम्न अनिरुद्ध नारायणाख्य पंचविध रूपस्य पंचरूपस्य भगवतः नारायणस्य अनुसन्धानं कर्तव्यम्। प्रत्येकं वर्णेन भगवतः यत्र गायत्री छन्दः भवति तत्र 24 अक्षराणि भवन्ति खलु। भगवतः केशवादि 24 रूपाणि भवन्ति। तेषां 24 रूपाणाम् अनुसन्धानं वर्णेन कर्तुं शक्यते। तत्र पादत्रयं भवति, पादत्रयेण भगवतः त्रिमूर्तेः रूपचिन्तनं कर्तुं शक्यते। विश्वतेजस प्राज्ञाख्य रूपस्य चिन्तनं कर्तुं शक्यते। एवम् अनेके आन्तरचिन्तनानि भवितुमर्हन्ति। अत्र तु पञ्चविशेषणानि सन्ति। अग्निं पुरोहितम् ईडे, अग्निं यज्ञस्य देवम् ईडे अथवा अग्निं यज्ञस्य होतारम् ईडे, अग्निं रत्नधातमम् ईडे, अग्निं यज्ञस्य ऋत्विजम् ईडे इत्येवं विशेषणमस्ति। पुरोहितम् इति शब्दस्य आचार्यः अर्थं वक्ति
सर्वेषां पुरतः एव हितं प्रददाति। सामान्यतः जनाः एतस्य यदा दुःखम् आगच्छति तदनन्तरं तस्य किमपि उपकारं ददाति। जनानां क्रमः एषः खलु। तस्य यदा एकः मार्गे गच्छन् स्खलनेन पतति तदनन्तरम् उत्थाप्य तस्य औषधोपचारादि कृत्वा उपकारं जनाः कुर्वन्ति। परन्तु भगवतः उपकारः कीदृशः? पुरोहितः। सः अपरहितः न, अनन्तरं हितं न ददाति इति न, परन्तु पुरतः एव हितं प्रददाति। लोके पुरोहिताः भवन्ति, पुरोधाः भवन्ति, पुरोधसः भवन्ति, पुरोधाः भवति। पुरोहितः इति किमर्थं तेषां नाम इति चेत् पुरः एव हितं सूचयति इति पुरोहितः। एतस्य इतः परं षण्मासानन्तरं सन्धिदोषः अथवा ग्रहचारविशेषः आगच्छति चेत् तन्निमित्तम् अपघातादिदोषः यदा सूचितः भवति तदा ततः पूर्वमेव शान्तिकर्म वेदपारायणादि कर्म कारयित्वा तद्वारा उत्तरत्र अहितं निराकृत्य पुरः एव हितं सम्पादयति इति कृत्वा एते पुरोहिताः भवन्ति। अथवा तत्र डुधानि धातोः दधातेर्हिः इति हि आदेशेन पुरतः निहितत्वात् पुरोहितः लोकस्य मार्गदर्शकः भवति इति कृत्वा एते पुरोधसः अथवा पुरोहिताः भवन्ति। एवं सामान्यतः पुरोहितत्वं लोके विद्यमानानां पुरोहितानां, परन्तु देवानामपि समग्रस्य अस्य ब्रह्माण्डस्य पुरः एव हितः एषः भवति इति कृत्वा अयं परमात्मा लोकसर्जकः, लोकस्य पुरः एव हितकारी, अतः पुरोहितशब्दाभिधेयः भवति। यज्ञस्य देवः, यज्ञस्य देवं ऋत्विजम् इत्यस्ति, यज्ञस्य देवम् इत्यपि अन्वयः कर्तुं शक्यते। देवम् इति प्रत्येकं विशेषणम् इति, यज्ञस्य ऋत्विजं देवम् इत्यपि अन्वयः कर्तुं शक्यते। देवशब्दस्य अत्र श्रीमदाचार्याः भाष्ये पञ्च अर्थान् अवादिषुः। अन्यत्र देवशब्दस्य अन्यान् अपि अर्थान् ते निरूपयन्। दिवु क्रीडा विजिगीषा इत्याद्यनेकेषु अर्थेषु दिवु धातुः वर्तते। तत्र क्रीडा विशिष्टः देवः इत्येकः अर्थः, दीव्यति प्रददाति इति देवः इति अपरः अर्थः। अत्र भगवान् नारायणः प्रददाति इदं चिन्तनीयं। देवः लोकसृष्टिं करोति, स्वयं गुणपूर्णः वर्तते, स्वयं दोषदूरः वर्तते इत्यादि स्वरूपचिन्तनेन भगवतः माहात्म्यं ज्ञायते। ततोप्यधिकमाहात्म्यं तदा विज्ञायते अस्माभिः यदा अस्मान् प्रति देवः इदं ददाति इति चिन्तनं यदा क्रियते। सृष्ट्यादिचिन्तनं तदर्थमेव कर्तव्यम्। एतेन भगवान् नारायणः अस्माकं महान्तम् उपकारं करोति इति ज्ञानं भवति। यदा तस्मिन् उपकर्तृत्वबुद्धिः जायते तदा प्रीतिः स्वयमेव अभिवर्धते। इयमेव प्रीतिः माहात्म्यज्ञानपूर्विकाया वर्तते, सा प्रीतिरेव भक्तिः इति कथ्यते। एतस्याः भक्तेः एव संसारात् निवर्तकता भवति इति भक्तेः माहात्म्यं वर्तते। तादृश भक्ति उद्रेकाय भगवता अस्मान् प्रति यः उपकारः जातः तस्य चिन्तनं कर्तव्यम्। तदुच्यते देवः इति देवस्य भगवतः चिन्तनं कर्तव्यम्। तन्देवं पितरं पतिं गुरुतमं वन्दे रमावल्लभम्। देवः सः इति चिन्तनं कर्तव्यम्। देवः नाम दीव्यति, प्रददाति। यः ददाति सः देवः। किं किं ददाति? यद्यदपेक्षितम्। अस्माकं प्राणधारणाय वायुः अपेक्षिता, अस्माकं स्थानाय भूः अपेक्षिता, वायुरपेक्षितः, भूमिरप्यपेक्षिता, अस्माकं पानाय भक्षणाय पृथिवी जलादिकम् अपेक्षितम्, तस्य पार्थिवस्य धान्यादेः पाकाय अग्निरपेक्षितः। एतेषां पञ्चानां भूतानाम् असन्निधौ अस्माकं प्राणधारणमेव अशक्यम्। इदं सर्वं केन दत्तं? पृथिवी अपु तेजो वायुवाकाशानां प्रदानं केन कृतं? तस्माद्वा एतस्मादात्मना आकाशः सम्भूतः, आकाशाद् वायुः, वायोरग्निः, अग्नेः आपः, अद्य पृथिवी, पृथिव्या ओषधयः, ओषधीभ्यः अन्नं,
अन्नात् अयम् अन्नरसमयः अयं पुरुषः तथा च अयं पुरुषः एतादृश शरीरधर्ता भगवतः सकाशादेव अस्ति इति कृत्वा सः देवः भवति सर्वं दीव्यति सर्वं प्रददाति इति देवः परन्तु तेन दानेन तस्य नीचता नास्ति अस्माभिः किञ्चित् अन्यस्मै दीयते चेत् वयं न्यूनाः भवेम अस्मासु न्यूनता दरीदृश्यते अस्माभिः तत् प्रत्यवितं भवति प्रत्युतं भवति परन्तु भगवति तथा नास्ति अनन्तः सः अतः देवः नाम कान्तियुक्तः पूर्णः तादृशं देवम् एवं यज्ञस्य ऋत्विजम् एतेषाम् अर्थः श्वः विस्तृततया पश्यामः इदानीं सामान्यम् अर्थं वदामि यज्ञस्य देवं यज्ञस्य ऋत्विजम् ऋत्विजः इत्युक्ते यज्ञस्य पूर्णतायां ये सहकुर्वन्ति ते सर्वेपि ऋत्विजः भगवान् एव अध्यात्मयज्ञम् एवं बाह्ययज्ञं च सर्वेषु ऋत्विक्षु स्थित्वा कारयति इति कृत्वा अयं यज्ञस्य ऋत्विक् भवति तत्रापि होता अध्वर्युः ब्रह्मा उद्गाता इत्यादयः तत्र ऋत्विजः भवन्ति तेषु ऋत्विक्षु होता ऋग्वेदी भवेत् अध्वर्युः यजुर्वेदी भवेत् उद्गाता सामवेदी भवेत् एवं अथर्ववेदज्ञानवान् चतुर्वेदी भवेत् ब्रह्मस्थाने विद्यमानः तथा च होतुः ऋग्वेदस्य च विशिष्य सम्बन्धः अस्ति इति ज्ञापनाय होतारम् इति ऋत्विक्षु विशेषं पुनः प्रदर्शयति होतारं रत्नधातमम् रत्नधातमः इत्यस्य सामान्यम् अर्थम् एवं वदन्ति रत्नधातमः नाम रत्नवान् रत्नधर्तृषु श्रेष्ठः इति धनवान् इत्यर्थं वदन्ति अत्र तु आचार्यः वदति रतिधारक उत्तमत्वात् रत्नधातम ईरितः रत्नशब्दः आनन्दबोधकः रमुक्रीडायां धातोः सकाशात् नच प्रत्यये सति रत्नशब्दः निष्पन्नः तथा च रत्नः रत्नं नाम रतिः आनन्दः रत्नं धत्ते इति रत्नधाः रत्नधा शब्दः आनन्दधारकं वक्ति अतिशयेन रत्नधाः रत्नधातमः अतिशयेन आनन्दयुतः आनन्द स्वानन्द स्वरूपः तादृशं भगवन्तं लोकोपकारकं होतारं होतारम् इत्युक्ते अस्माकम् इन्द्रियेषु स्थित्वा विषयान् अन्ये इन्द्रियाग्निषु जुह्वति इति क्रमेण अस्माकम् इन्द्रियेषु स्थित्वा विषयाणां होतारं भगवन्तम् अग्निनामकम् अग्निस्थं देवम् ईडे अहं स्तोत्रं करोमि इति प्रथममन्त्रस्य अर्थः सर्वस्यापि मन्त्रस्य श्रीमन्मध्वाचार्यः अर्थत्रयम् अस्ति इति वदति आध्यात्मिकः एकः अर्थः नाम शरीरस्थितत्वेन भगवतः उपासनाय एकः अर्थः आदिभौतिकः द्वितीयः अर्थः अग्निविषये भूतविषये अर्थः अपि तस्य भवति अथवा यज्ञादिविषये अर्थः भवति अयम् आदिभौतिकः तृतीयः मुख्यः अर्थः वर्तते आदिदैविकः अर्थः परमात्मा नारायणः एतस्य मन्त्रस्य प्रतिपाद्यः इति सः मुख्यः अर्थः परममुख्यवृत्त्या प्रतिपाद्यते तदनन्तरम् अध्यात्मनि नाम अस्माकं शरीरे भगवदुपासनं कथं कर्तव्यम् इत्येषः अपि अर्थः प्रतिमन्त्रं वर्तते इति निरूपयति तादृशान् अर्थविशेषान् पुनः श्वः 6 वादने यदा वयं सर्वे अत्रैव गूगल मीट मध्ये अथवा जूम मध्ये यथा मिलामः तदा चिन्तयामः तावत्पर्यन्तं भवतां सर्वेषामपि एतावन्तं कालं क्लिष्टं विषयं शृण्वन्तः भवन्तः उपकृतवन्तः उपकारं यावन्तं प्राप्तवन्तः इति न जाने अहं परन्तु वक्तुः मम उपकारं भवन्तः कृतवन्तः इति कृत्वा भवतां हार्दं धन्यवादं समर्प्य विशिष्य एतस्य अवकाशदानाय सर्वेषाम् अधिकारिणं विशिष्य गुरुं श्री विद्याप्रसन्नतीर्थ श्रीपादं कुक्के सुब्रह्मण्यस्य सम्पुटनरसिंहस्य मठस्य पीठाधिपं भक्त्या प्रणम्य मदीयात् अल्पीयसा वाग्व्यापारात् अहं विरमामि। नमस्काराः।